हनुमते नमः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरं। यतकृतं देवदेवेन ध्यानं हनुमतः प्रियं। पंसवक्त्रं महाभीमं त्रिपंसनजनिर्युतं बाहुभिर्दशशिर्भिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटिकोटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रते शुभपुषं भीषणं भजनाशनं। पश्चिमं गरुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंह वेताल जररोगादिकृन्तनम्। ऊर्ध्वं हजाननं घोरं दानवान्तकरक्रमं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं। जघानशरणं तत्स्यात् सर्वशत्रुहरं परं। ध्यात्या पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं तारजं तं कमण्डलुं। भिण्डीपालं ज्ञानमुद्रां दशभिमुनिपुङ्गवम्। एतन्ययुद्धजालानि धारजं तं भजाम्यहम्। प्रेतासन्नुपवस्थितं तं सर्वाभरणभूषितं दिव्यमाल्यम्बरं धरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमर्चं देवं हनुमदिशतु मुखम्। पञ्चास्यं सुतमनेकविचित्रवर्ण वक्त्रं शशाङ्कशिखरं कपिराजवर्जं। पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमाद्यं मीनसं मनसा स्मरामि। मर्कटेशं महोतासं सर्वशत्रुहरं परं। शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर। हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिखति वामतले। यदि नश्यति नश्यति हत्तुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो हनुमते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ श्री हनुमते नमः। ॐ श्री हनुमते नमः। ॐ श्री हनुमते नमः।